परमामाद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीं अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां नत्वा सरस्वतीं देवीं शुद्धां पुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् ॐ शान्तिः शान्तिः शान्तिः। नीडवशीकृति इत्यत्र षष्ठ्यर्थे सप्तम्यौ कदाचन बालमनोरमायां लिखितमस्ति, किन्तु अन्यत्र कुत्रापि अस्मिन् विषये विचारः न वर्तते। षष्ठ्यर्थे सप्तम्यौ इति। अतः अहं यद् समाधानम् उक्तवान् अस्मिन् विषये, धातोः इति पञ्चमनिर्देशः वर्तते, कृति वशीकृति इति सप्तमनिर्देशः। तेन अत्र किं भवति, सप्तम्यन्तस्य षष्ठ्यन्ते विपरिणामः भवति, वशादेः कृतः इति भवति। तत्र यथा डहस्य धुट्, डात्परस्य सस्य धुड्वा, तत्र सि इति सप्तम्यन्तं वर्तते, किन्तु पंचमी निर्देशस्य बलीयत्वात् अत्र भवति सि इत्यस्य षष्ठ्यन्तरूपेण विपरिणामः भवति। तथैव अत्र समाधानं ज्ञातव्यं यत् वशादेः कृतः सूत्रे सप्तमी वर्तते, किन्तु अर्थः षष्ठीभक्ते भवति, यतः पंचमी निर्देशबलेन धातोः इति अधिकारसूत्रं प्रचलति। एषा समस्या तु अस्ति अत्र। यद्यपि धातोः इति पदमपि तत्र न वर्तते, सप्तमाध्यायस्य सूत्रमिदं नीडवशीकृति। अध्याहारः तु भविष्यति। ये वशादय कृतप्रत्ययाः केभ्यः भवन्ति? धातुभ्यः एव भवन्ति। यद्यपि धातु इति अधिकारसूत्रं न अत्र स्यात्, अहं तथैव सम्यक् न दृष्टवान् अत्र, यतः अहं चिन्तितवान् धातुः इति अधिकारस्थम् एव एतत् सूत्रं, किन्तु एतत् सूत्रं तु सप्तमाध्यायस्य वर्तते। अतः आक्षिप्तधातोः इति पदम् अत्र वर्तते। आक्षेपः भवति, कस्मात् एते प्रत्ययाः भवन्ति, धातोः भवन्ति। अतः अत्र वशीकृति इति सप्तम्यन्तस्य षष्ठ्यन्तरूपेण अर्थः। काशिकायां दृष्टवान् अहम् ईषत्, तथैव जङ्गमवाण्यामेव वर्तते। तत्र अस्मिन् विषये किमपि न लिखितं, केवलं बालमनोरमायामेव एतावत् लिखितं षष्ठ्यर्थे सप्तम्यौ। तदा तस्मिन् दिने अस्माकं चर्चा सञ्जाता अस्मिन् विषये। षष्ठ्यर्थे सप्तम्यौ इति लेखने सति अत्र षष्ठी विभक्तेः प्रयोगे सति तु वशादौ इत्यत्र तदादिविधिर्न भवेत् इति अस्मिन् विषये चर्चा जाता। इदानीं सरलमेव समाधानं भवन्तः चिन्तयन्तु, अनन्तरम् अस्मिन् विषये विचारं करिष्यामः। धातोः इति आक्षिप्ताधिकारात् अत्र सप्तम्यन्तस्य षष्ठ्यन्ते विपरिणामः भवति इति। अग्रे चलामः। क्विप् च इत्यत्रापि सिद्धान्तकौमुद्यां, लघुसिद्धान्तकौमुद्यां वा उभयत्र दृश्यते इति पदं लिखितम्। अयमपि दृश्यते इति, किन्तु काशिकायां दृश्यते इति नास्ति। तत्र सोपपदेभ्यः निरुपपदेभ्यः धातुभ्यः क्विप् प्रत्ययः स्यात् इति विधानं तत्र कृतमस्ति। दृश्यते इति न लिखितं तत्र। अन्यथा दृश्यते इति कथनेन किं भवति, विशिष्टात् धातुः अयं विहितः, किन्तु अन्येभ्यः धातुभ्यः अपि दृश्यते इति। यद्यपि अस्यापि विधानं कृतमस्ति, सत्सु द्विष द्रुह दुह युज विद भिद छिद जीनि राजाम् उपसर्गेऽपि क्विप् इति लिखितं। क्विप् प्रत्ययः इत्युक्ते तत्रैव क्विप् प्रत्ययः विहितः, किन्तु अन्यत्रापि दृश्यते इति भावः अत्र। किन्तु काशिकायाम् उक्तम् अनेन सूत्रेणैव क्विप् प्रत्ययः विधीयते, अस्यैव विस्तार कारकं तत् सूत्रं। सत्सु द्विष द्रुह दुह युज विद भिद छिद
जीनी राजामुपसर्गे क्विप् इति सूत्रं किं वर्तते? अस्यैव सूत्रस्य विस्तारकं सूत्रं वर्तते। एकं सामान्यं सूत्रं, सामान्यसूत्रस्यैव तत्र विशेषाणि सूत्राणि भवन्ति। पाणिन्याष्टाध्याय्यां बहुषु स्थलेषु एतद् वर्तते। व्यत्ययो बहुलम्, अस्यैव विस्तारः वर्तते। बहुलं छन्दसि, बहुलं छन्दसि, बहुलं छन्दसि, बहूनि सूत्राणि सन्ति। एकस्यैव सूत्रस्य विस्तारः। तथैव अत्रापि क्विप् च इति सूत्रेण क्विप् प्रत्ययस्य विधानं क्रियते। यत् च विशिष्टेभ्यः धातुभ्यः क्विप् विहितः तत्तु अस्यैव विस्तारकं सूत्रम् इति काशिकामतम्। एतेषां मतानुसारेण, सिद्धान्तकौमुद्यादि मतानुसारेण दृश्यते इति लिखितं, किन्तु अर्थः तैः एतावानेव कृतः यत् सर्वेभ्यः धातुभ्यः क्विप् दृश्यते। सर्वेभ्यः धातुभ्यः दृश्यते इति कथं तर्हि? सर्वेभ्यः धातुभ्यः भवति स्यात् इति विधानमेव तत्र। दर्शनं तस्मिन् दिने वयं विचारितवन्तः, कस्यचित् दर्शनम् अत्र भवति इत्युक्ते सः सर्वदा अत्र नास्ति, कदाचन अत्रापि दृश्यते। यस्य यत् स्थानं तत्तु तस्य स्थानमेव, तत्र दृश्यते इति कथनं न अनुचितं, उचितं नास्ति तत्र। यस्य यत्र स्थानं तस्य दर्शनं तत्र भवत्येव न वा? तर्हि दृश्यते इति कथनेन कथं? गंगा, भागीरथी हिमालये अपि दृश्यते वा? अत्र उत्तराखण्डे अपि दृश्यते। उत्तराखण्डे अपि दृश्यते, किं तत्र अस्ति एव सा। यदि केनचित् माध्यमेन अन्यस्मिन् प्रान्ते गंगा नीयते, गंगा विकल्प क्या तंत्र वर्तते न वा? तेन माध्यमेन यदि गंगा नीयते तदा तत्र भवति दृश्यते इति। तत्रापि गंगा दृश्यते नास्ति, किन्तु केनचित् प्रकारेण तत्र दर्शनविषयः भवति। क्विप् च इति सूत्रस्य अर्थः सिद्धान्तकौमुदीकारेण एतादृशः कृतः यत् अयमपि दृश्यते, अयं प्रत्ययोपि अन्येभ्यः धातुभ्यः दृश्यते इति। केभ्यश्चित् धातुभ्यः विहित अन्येभ्यः सर्वेभ्यः धातुभ्यः दृश्यते इति कथनेन तत्र व्याख्यानं समीचीनं न प्रतिभाति। सर्वेभ्यः धातुभ्यः अयं प्रत्यय विहितः अनेन सूत्रेण, क्विप् च इति सूत्रेण किं कृतं कार्यं? सर्वेभ्यः धातुभ्यः क्विप् प्रत्ययः विहितः। अग्रे अस्माकं विचारः अद्य भविष्यति। सुप्यजातौ निणिस्ताच्छीले। सुपि सप्तमी विभक्ति एकवचनम्, अजातौ सप्तमी विभक्ति एकवचनम्, ऋणिः प्रथमा विभक्ति एकवचनम्, ताच्छीले सप्तमी विभक्ति एकवचनम्। तस्य शीलं तच्छीलं, तत्शीलम् अस्य यदि तच्छीलः तस्य भावः ताच्छील्यं। ताच्छील्यं स्वभाव अयम् अर्थः भवति। तत्शीलम् अस्य, सः तत्शीलः शीलवान् पुरुषः। शीलः अपि स्वभावः भवति। स्वभाववान् स्वभाववती पुरुषे कः धर्मः तिष्ठति? स्वभाववती पुरुषे कः धर्मः? स्वभावः। गुणवती घटे कः धर्मः? गुणः। तथैव शीलवान् तत्शीलः, तत्शीलम् अस्य, सः तत्शीलः इत्युक्ते शीलवान्, तस्य भावः ताच्छील्यम् इत्युक्ते शीलवती पुरुषे विद्यमानः यः शीलधर्मः स्वभावः, तस्मिन् अर्थे अत्र धातुः प्रत्यय विधीयते। स्वभावे गम्यमाने सति स्वभावस्य यदि बोधनं कर्तव्यं चेत् धातुः णिनि प्रत्ययः स्यात्, किन्तु जाति भिन्ने सुबन्ते उपपदे सति जातिवाचकं यद् उपपदं न वर्तते तादृशे सुबन्ते उपपदे सति धातुः णिनि प्रत्ययः स्यात्। तत्शीलस्य बोधनं कर्तव्यं चेत्, स्वभावस्य बोधनं कर्तव्यं चेत्
यथा उदाहरणेन स्पष्टं भविष्यति। पश्यन्तु, उष्णं भोक्तुं शीलम् अस्य, उष्णं भोक्तुं शीलम् अस्य। उष्णभोजनं यस्य स्वभावः वर्तते, यः सर्वदा उष्णमेव भुङ्क्ते, शीतं भोजनं न करोति। उष्णम्, उष्ण इति पदं जातिवाचकं नास्ति। उष्णता जातिवाचक उष्णपदम् इति तु न वर्तते। अतः जातिशब्दस्य अर्थः कः भवति? तत्र अग्रे जातिशब्दस्य व्याख्यानं लिखितमस्ति स्त्रीप्रत्ययप्रकरणे। जाति स्त्री लिङ्गानाञ्च न सर्वभाग। तत्र आरम्भः कः वर्तते? आकृतिग्रहणा जातिः लिङ्गानाञ्च न सर्वभाग सकृताख्यातनिर्ग्राह्या गोत्रञ्च चरणैः सह आकृत्या यस्य ग्रहणं भवति। आकृत्या अयं श्वा कुक्कुरः, अयम् अश्वः, अयं मनुष्यः इति आकृत्या एतेषां ग्रहणं भवति। वा अयं ब्राह्मणः, अयं क्षत्रियः इति शब्दापि जातिवाचकाः सन्ति। पूर्वं तु आकृत्या यस्य ग्रहणं भवति, अयं बालकः इति ग्रहणम् आकृत्या भवति। अपरं तादृशं पदार्थं दृष्ट्वा पुनः अयमपि बालकः इति प्रतिपादनस्य आवश्यकता न भवति। अल्पवयस्कः बालकः वर्तते, वयम् अटनाय गच्छामः, तत्र कुत्रचित् वर्तते अश्वः, तं दृष्ट्वा सः पृच्छति अयं कः? तदा पिता उत्तरं यच्छति अयम् अश्वः। अग्रे गत्वा तादृशः अपरः पशुः दृश्यते, तदा सः बालकः पृच्छति वा अयं कः इति? सः वदति अश्वः, पूर्वमेव वदति, सः ज्ञातवान् अश्वः अस्ति। यतः आकृत्या गृहीतं, तेन आकृत्या ग्रहणं भवति। लिङ्गानाञ्च न सर्वभाग सकृताख्यातनिर्ग्राह्या, यः शब्दः सर्वस्मिन् लिङ्गे प्रयुक्तो न भवति। तथा च एकवारम् उपदेशेन एव अवशिष्टेषु यस्य ग्रहणं भवति। एकवारं कथनेन अवशिष्टेषु यस्याः कथनं भवति, येन शब्देन स शब्दजातिवाचकः। यथा इयं ब्राह्मणी, इयं ब्राह्मणी इति कथनेन तत्र विद्यमानाः ये पुरुषाः, ये बालकाः, ते सर्वे ब्राह्मणाः सन्ति न वा? ते अन्ये वर्तन्ते। ब्राह्मण्याः सन्निकटाः विद्यमानाः ये जनाः वा ये बालकाः, ते सर्वे ब्राह्मणाः सन्ति, शूद्राः वा? ब्राह्मणाः। ब्राह्मणी इति कथनेन सर्वेषां ब्राह्मणत्वं सूचितं भवति। अतः ब्राह्मणी इति शब्दः जातिवाचकः तत्र उक्तम्। तथा च गोत्र प्रत्ययान्तः ये शब्दाः, वासुदेवः, पुनः तत्र दाक्षिः, अपत्यार्थे ये प्रत्ययाः जाताः, ते सर्वे जातिवाचकाः इति तत्र उक्तमस्ति। अत्र उक्तं जातिवाचकः यः न वर्तते शब्दः, जातिवाचकं यत् पदं न भवति, तस्मिन् उपपदे सति। उष्ण इति पदं जातिवाचकं न वर्तते। उष्ण यः पदार्थः वर्तते, गुणः वर्तते, गुणस्य कश्चन आकारः वर्तते वा? येन आकारेण तस्य ग्रहणं भवेत्। उष्णतायाः आकारः न वर्तते। उष्ण इति पदं जातिवाचकं नास्ति। जातिवाचकत्वस्य अभावात् अस्मिन् उपपदे सति भुजधातोः णिनि प्रत्ययः विधीयते। जाति भिन्नार्थके सुबन्ते उपपदे सति धातोः णिनि प्रत्ययः स्यात् इति सूत्रेण विधीयते। यदि स्वभावगम्यमानः वर्तते चेत् स्वभावस्य बोधनं कर्तव्यम् अस्ति चेत् विग्रहवाक्यं भवति उष्णं भोक्तुं शीलम् अस्य वा उष्णं भुङ्क्ते इत्यपि द्वित्रिप्रकारेण अस्य विग्रहवाक्यं
भवति। उष्णं भोक्तुं शीलमस्य लौकिकविग्रहवाक्यम् अलौकिकविग्रहवाक्यं भवति उष्णङ्गस् भुजनिनि। उष्णङ्गस् भुजनिनि भुजनिनि। निणि निणि प्रत्ययस्य इन् अवशिष्यते। इन् प्रत्यये परे सति भुज धातोः उपधायाः गुणः भवति पुगन्तलघुपधस्य च इति सूत्रेण। भोजिन् इति कृदन्तः शब्दः निष्पद्यते भोजिन्। उपपदं वर्तते उष्णङ्गस्। उपपदस्य कृता समासः भवति पूर्वं। गतिकारक उपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषया कृदन्तेन सह उपपदस्य पूर्वं समासः भवति अनन्तरं सुबुत्पत्तिः। समासे सति किं भवति? प्रातिपदिकसंज्ञकस्य सुपः लुग् भवति। उष्णभोजिन् उष्णभोजिन् इति इदानीं प्रातिपदिकं सम्पन्नम्। उष्णभोजिन् उष्णभोजिन् अस्य प्रातिपदिकस्य प्रथमायां किं रूपं? प्रथमायाः एकवचने उष्णभोजी इनः पूषार्यम्णां शौ इति नियमेन अत्र दीर्घस्तु न भवेत् किन्तु सौ च इति सूत्रेण उक्तं। सुप्रत्यये परे सत्यपि इण्णन्तानाम् उपधायाः दीर्घः स्यात्। दीर्घे सति उष्णभोजीन् सुप्रत्ययस्य हल्ग्याभ्यो दीर्घः सुतिस्य पृक्तं हल् सूत्रेण लोपः। नकारस्य न लोपः प्रातिपदिकान्तस्य सूत्रेण लोपः। उष्णभोजी इति पदं निष्पन्नम्। उष्णभोजी उष्णभोजिनौ उष्णभोजिनः। उष्णभोजी शब्दस्य कः अर्थः वर्तते? उष्णं भोक्तुं शीलमस्य उष्णभोजनं यस्य स्वभावः वर्तते तदेव शीतभोजी इति भवति। तत्र प्रियवादी प्रियं वक्तुं शीलम् अस्य सः प्रियवादी सत्यवादी असत्यवादी इति भवति। अत्र मितं भाषति इति मितभाषी स्वल्पमेव भाषते स मितभाषी भवति। अनेन प्रकारेण एतस्य उदाहरणानि भवन्ति सुप्यजातुनिनिस् ताच्छीले। किन्तु जातिवाचके उपपदे सति निणि प्रत्ययः न भवति। यथा ब्राह्मणान् आमन्त्रयितुं शीलं यस्य ब्राह्मणान् आमन्त्रयितुं निमन्त्रयितुं शीलम् अस्य। अत्र आमत्रि धातुः आङ् उपसर्गपूर्वक मत्रि धातुः निणि प्रत्ययः न भवति। किमर्थं न भवति? जातिवाचकः ब्राह्मण इति पदं जातिवाचकं वर्तते। जात्यै भिन्नार्थवाचके सुबन्ते उपपदे सति यत् सुबन्तं जात्यर्थस्य बोधकं न वर्तते तस्मिन् उपपदे सत्येव धातुः निणि प्रत्ययः सूत्रेण विधीयते। अग्रे अपि निणि प्रत्यय विधायकं सूत्रमिदं वर्तते। क प्रत्ययः वर्तते। उदाहरणं दीयते भवति ब्राह्मणानां तत्र ब्राह्मणान् आमन्त्रयिता तत्र त्रिच् प्रत्ययो एव भवति सामान्यरूपेण। त्रिन् वर्तते अग्रे त्रिन् प्रत्ययस्यापि कथनं करिष्यते। तच्छील्यार्थे तच्छीलार्थे एव भवति। त्रिषु कर्तृषु भवति तच्छीलकर्ता तद्धर्मकर्ता तत्साधुकार्यकर्ता। तत्र त्रिन् इति एव सूत्रं। कर्ता कटान् कटान् कर्तुं शीलम् अस्य सः कटान् कर्ता इति एव भवति। तत्र समासः न भवति। किमपि समासस्य षष्ठीसमासस्य कटान् कर्तुं शीलम् अस्य त्रिन् प्रत्ययः जातः। त्रिण्णन्तेन सह उपपदस्य समासः तत्र न जातः। तत्पुरुषे कृति बहुलतया समासः तत्पुरुषे कृति बहुलं सूत्रं तु विभक्ते अलुक् करोति बाहुल्येन। तर्हि समासः तत्र न क्रियते। षष्ठीसमासः तु नास्ति। अत्र कटान् कर्ता तत्र षष्ठी तु नास्ति द्वितीया एव वर्तते। षष्ठी विभक्तिस्तु न भवति। अस्मिन् विषये तु भवतु नाम किं तत्र वर्तते षष्ठी विभक्तेः निषेधकं सूत्रं तत्र वर्तते।
न लोकाव्ये निष्ठा खलर्थत्रिणां त्रीन् प्रत्ययस्य योगे षष्ठी विभक्तिर्न भवति कर्मणि। किन्तु समासः केन कारणेन न भवति तत्र वर्तते किमपि सूत्रं, निषेधकं सूत्रं। कृदन्तेन सह समासः अत्र कथं निषिध्यते? न निर्धारणीति षष्ठी समासेव निषेधकानि सूत्राणि इमानि। अथवा एतदेव बोद्धव्यं तत्र यत् बहुलतया समासः भवति इत्युक्ते कुत्रचित् समासः न अपि भवति। तस्मिन् स्थले वयं विचारं करिष्यामः कटान् कर्ता इत्यत्र समासः किमर्थं न जातः, अस्मिन् विषये विचारं वयं तत्रैव करिष्यामः। आमन्त्रयिता त्रीन् प्रत्यये तत्र जातः। मनः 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 इति पंचमी विभक्तेः एकवचनं मनः। दिवादिगणस्य यः धातुर्वर्तते मन ज्ञाने, अस्मात् धातोः अपि सुबन्ते उपपदे सति णिनि प्रत्ययः स्यात्। मनः मूलधातोः एव अनुकरणम् अत्र कृतं। मन धातुर्वर्तते न वा, तस्यैव अनुकरणं कृत्वा अनुकरणं किं भवति, प्रकृतिवत् भवति, प्रकृतिवत् न अपि भवति, तेन प्रातिपदिक संज्ञा जायते मन धातुः। शप निर्देशः नास्ति, धातुस्तु दिवादिगणस्य, तत्र शप् विकरणं कथं? तथा च पंचम्यन्तं पदमिदं शपा निर्देशे सति भवेत् मनात्। मनः मन ज्ञाने इति धातोः सुबन्ते उपपदे सति णिनि प्रत्ययः स्यात्। तर्हि किं सुप्यजातौ णिनिस्ताच्छील्ये इति सूत्रेण मन ज्ञाने धातोः णिनि प्रत्ययः न भवेत् वा? भवेत् न वा? भवेत्, भवति एव। तेन सूत्रेण अपि णिनि प्रत्ययस्तु प्राप्तः एव, किन्तु अत्र सुपि इति कथनेन जातिवाचके सुबन्ते उपपदे सत्यपि अनेन णिनि प्रत्ययः भवति। दर्शनीय बाणी आत्मानं दर्शनीयं मंतुं शीलं यस्य आत्मानं दर्शनीयं मन्यते स भवति दर्शनीयमानी। तत्र जातिवाचकम् उपपदं भवेत् चेदपि णिनि प्रत्ययः भवत्येव। कश्चन स्त्री वर्तते, स्त्री सा स्वात्मानं पुरुषं मन्यते, तदा सा स्त्री वर्तते पुरुषमानिनी। सा स्त्री पुरुषमानिनी। पुरुष इति शब्दः जातिवाचकः वर्तते, विशिष्टा आकृतिर्वर्तते पुरुषस्य, किन्तु तत्र अपि भवति णिनि प्रत्ययः। जातिवाचके उपपदे सत्यपि मन धातोः णिनि प्रत्ययः भवति, णिनि प्रत्ययः स्यात् इति सूत्रेण विधीयते। यदि सुप्यजातौ णिनिस्ताच्छील्ये इति सूत्रेण णिनि प्रत्ययः स्यात् चेत् जातिवाचके उपपदे सत्येव भवेत्। नहीं, जाति भिन्न अर्थवाचके उपपदे सत्येव भवेत्, किन्तु मन धातुः तु सुबन्ते उपपदे सति तत् सुबन्तं जातिवाचकं भवतु अथवा जाति भिन्न अर्थबोधकं भवतु, कस्मिंचित् अपि सुबन्ते उपपदे सति मन धातुः णिनि प्रत्ययः स्यात् स्वभाव अर्थे गम्यमाने सति इति सूत्रेण अत्र णिनि प्रत्यय विधीयते। केवलम् अत्र आरक्षणं मन धातु कृते एव। अन्येभ्यः धातुभ्यः णिनि प्रत्ययः तदा एव भवति यदा जाति भिन्नार्थे उपपदे सति, जाति भिन्नार्थबोधकम् उपपदं वर्तते चेत्। किन्तु मन धातुः तु अन्यस्मिन् उपपदे सत्यपि, जातिवाचके उपपदे सत्यपि णिनि प्रत्ययः स्यात् इति सूत्रेण विधीयते। दर्शनीयं मन्यते, आत्मानं दर्शनीयं मन्यते, अथवा दर्शनीयं मंतुं शीलम् अस्य। दर्शनीयमानी कः भवति? यः स्वात्मानं दर्शनीयं मन्यते स दर्शनीयमानी, वा यः अपरं दर्शनीयं मन्यते स दर्शनीयमानी।
आत्मानं उभयमपि अत्र स्वमनने परमनने कश्चन पुरुषः स्वात्मानं दर्शनीयं मन्यते तथा च स एव पुरुषः अन्यं कञ्चन मनुष्यम् अन्यं कञ्चन पदार्थं दर्शनीयं मन्यते। सुन्दरं दर्शनीयम् इत्युक्ते किं भवति? सुन्दरं। तर्हि मनुष्याः दर्शनीयमन्यः वर्तन्ते एव, किन्तु दर्शनीयमानिनः अपि सन्ति। दर्शनीयमानिनः इत्युक्ते ये स्वात्मानं दर्शनीयं मन्यन्ते अथवा अन्यानपि दर्शनीयं मन्यन्ते। होते वा पुरुषाः वा कश्चन युवानः वा युवा पुरुषः किं मन्यते? एषा बह्वी सुन्दरी इति स मन्यते। स पुरुषः तस्याम् आसक्तः कस्याञ्चित् बालिकायां, तदा सः पुरुषः तां किं मन्यते? दर्शनीयां मन्यते। इयं बहु दर्शनीया सुन्दरी इति तस्य धारणा भवति। तस्य दृष्टौ सा सुन्दरी, तस्याः दृष्टौ सः सुन्दरः भवति न वा? अतः एव प्रेम भवति तत्र उभयत्र तयोः। दर्शनीयमानी आत्मानं दर्शनीयं मन्यते वा अन्यं दर्शनीयं मन्यते। स्वमाने परमाने च उभयत्र अपि स्मृतः निनिः। निनि प्रत्ययः स्वात्मानं मनने अपि भवति, अन्यस्य मनने अपि भवति। अतः दर्शनीयमानी शब्दस्य अर्थः स्वात्मानं सुन्दरं मन्यते, स्वात्मानं सुन्दरं मन्यते अथवा अपरमपि सुन्दरं मन्यते। स भवति दर्शनीयमानी, सत्यत्वमानी, मिथ्यामानी। जगत् मिथ्या इति मन्तुं शीलमस्य। जगत् मिथ्या वर्तते इति स्वीकर्तुं शीलं कस्य वर्तते? ज्ञानी वर्तते, अद्वैत वेदांती वर्तते, सः तथैव मन्यते यत् इदं जगत् मिथ्या, मिथ्यामानी इति। अचिदाभास वर्तते, स मिथ्यामानी वर्तते, स स्वात्मानमेव मिथ्या मन्यते। पञ्चदशाः विषयः मिथ्यामानी जातमेतत्। इदानीम् आत्ममन्नस्य विचारः न जातः, किन्तु अहम् अग्रिमं विषयम् उक्तवान्। अत्र तु केवलं दर्शनीयं मन्तुं शीलम् अस्य। कञ्चित् पदार्थं सुन्दरम् इति यः मन्यते, सुन्दरम् अस्ति इति स्वीकर्तुं यस्य स्वभावः वर्तते, अयं पदार्थः बहु सुन्दरः इति। कमपि पदार्थं दृष्ट्वा कश्चन पुरुषः किं वर्तते? बहु सुन्दरम् इति वदति। दिव्यं दिव्यम् इति। एकः छात्रः आसीत् पूर्वम्, अयोध्यावासी एव। सर्वं पदार्थं दृष्ट्वा दिव्यं, बहु दिव्यः। मार्गः बहु दिव्यः वर्तते, पादत्राणं बहु दिव्यं, वस्त्रं बहु दिव्यं। सर्वेषां पदार्थानां कृते दिव्यं दिव्यम् इत्यस्य शब्दस्य प्रयोगं सः करोति स्म। रामगोविन्दः आसीत्। दिव्यं दिव्यम् इति। दिव्यमानी, दिव्यं मन्तुं शीलं यस्य सः दिव्यमानी इति भवति तत्र दर्शनीयमानी। इदानीं स्वात्मानमेव मन्यते यः स्वात्मानं मन्यते, यः मन्यते स्वात्मानमेव मन्यते। मन धातोः कर्ता अपि स्वयं, कर्म अपि स्वयं इति यदा भवति तदापि सुबन्ते उपपदे सति धातोः खश प्रत्ययः निणि प्रत्ययश्च विधानाय सूत्रम् अग्रिमं प्रवर्तते। चैत्रः स्वात्मानं पंडितं मन्यते। चैत्रः स्वात्मानं पंडितं मन्यते। प्रश्नः वर्तते, मन्यते धातोः कर्ता कः वर्तते? चैत्रः। मन्यते धातोः कर्म किं वर्तते? चैत्रः। मन्यते, चैत्रः मन्यते। कं पंडितं मन्यते? स्वात्मानं पंडितं मन्यते। शृणोसि? चैत्रः स्वात्मानं पंडितं मन्यते वा मूर्खं मन्यते, यः कोऽपि मन्यते। यः मन्यते स एव कर्ता, यं मन्यते स तस्य कर्म। कर्ता अपि स्वयं, कर्म अपि स्वयं। तदा सुबन्ते उपपदे सति मन धातोः खश प्रत्ययः स्यात्।
चकारेण नीनि प्रत्ययोपि स्यात् विधानाय सूत्रमिदं प्रवर्तते आत्ममाने खश्च आत्ममाने खश्च आत्ममाने सप्तमी विभक्ति एकवचनं खश प्रथमा विभक्ति एकवचनं च इति अव्ययम् आत्मनः मानम् आत्ममानं तस्मिन् आत्मनः मनने आत्मनः मनने विद्यमानः यः मन धातुः आत्ममाने मनः उपरिष्टात् मनः इति पदम् अनुवर्तते आत्ममाने मनः इत्युक्ते स्वात्मानं मनने अर्थे विद्यमानः यः मन धातुः स्वात्मानं मननम् अस्मिन् अर्थे विद्यमानः यः मन धातुः स्वकर्मके मनने वर्तमानात् मन्यते व्याख्यानं कृतं स्वकर्मके मनने इत्युक्ते स्वयं स्व एव कर्म यस्य स्व इत्युक्ते कर्ता एव यस्य कर्म वर्तते यस्य मन धातुः यः कर्ता स एव मन धातु यदा कर्म भवति तदा तद् मननं वर्तते स्वकर्मकं तद् मननं कीदृशं स्वकर्मकं स्व एव कर्म यस्य मननस्य तद् मननं स्वकर्मकं तस्मिन् मनने विद्यमान यः मन धातुः तादृशे मनने यदा अस्माकं मननं द्विविधं स्वयमेव कर्म वर्तते यस्य मननस्य तादृशमेकं मननम् अपरं कर्म वर्तते यस्य मननस्य तद् द्वितीयं मननम् आत्मानमेव अहं मन्ये अहम् आत्मानमेव पण्डितं मन्ये वा अहं भवन्तं पण्डितं मन्ये अत्र अस्ति न वा भेदः अहं भवन्तं पण्डितं मन्ये अत्र यथा अहम् अजयं पण्डितं मन्ये अत्र मन धातोः कर्म किम् अजय वर्तते अजयं पण्डितम् अहं कर्ता अस्मि मन धातोः कर्म वर्तते अजयः किन्तु अहम् आत्मानं पण्डितं मन्ये तदा मन धातोः कर्ता कर्म च उभयम् अहमेव इत्युक्ते द्विविधं मननम् अभवत् न वा परकर्मकमननं स्वकर्मकमननम् अत्र स्वकर्मकमनने विद्यमानः यः धातुः मन धातुः स्वकर्मके मनने विद्यमानः यः धातुः स्वकर्मकमननस्य बोधकः यः मन धातुः तस्मात् मन धातोः सुबन्ते उपपदे सति खश प्रत्ययः स्यात् तादृशात् मन धातोः सुबन्ते उपपदे सति खश प्रत्ययः स्यात् सूत्रे चकारेण खश्च इति चकारेण किं क्रियते उच्यते चात् निनिः चकारेण किं भवति अत्र निनि प्रत्यय अपि भवति स्वकर्मकमनने विद्यमानात् मन धातोः सुबन्ते उपपदे सति खश प्रत्ययः भवति तथा च निनि प्रत्ययोपि भवति उदाहरणं पंडितम् आत्मानं मन्यते आत्मानं पंडितं मन्यते चैत्रः तर्हि अत्र कर्ता कः चैत्रः कर्म किं चैत्र उभयं चैत्र एव वर्तते तत्र शङ्का अपि कर्तव्या भवद्भिः किन्तु भवन्तः न कुर्वन्ति श्रद्धालवः भवन्तः सर्वे यः कर्ता तदेव कर्म कथं कर्मकर्तृविरोधः भवति न वा कश्चन पश्यति कं पश्यति स्वात्मानमेव पश्यति स्वात्मनः दर्शनं कथं तत्र वयं शृणुमः तर्हि किं स्वात्मानमेव शृणुमः वा श्रोता भिन्नः वर्तते श्रवणविषयः भिन्नः वर्तते अत्र तु उभयम् एकं कथम् इति शङ्कायां सत्यां तत्र समाधानं कर्तव्यं कर्ता इत्युक्ते किं भवति यः जीवः वर्तते चेतनः अन्तःकरणविशिष्टचैतन्यं स भवति जीवः स कर्ता वर्तते शरीरविशिष्टः तत्र शरीरोपि आगच्छति स सर्वं मिलित्वा कर्ता भवति किन्तु कर्म किं वर्तते कर्म केवलं शरीरं किं भवति शरीरं भवति कर्तृत्वं विशिष्टे वर्तते कर्मत्वं
केवल शरीरे वर्तते। अतः अत्र भेदः वर्तते। अहं स्वस्य मुखं द्रष्टुं शक्नोमि न वा स्वं नेत्रमपि द्रष्टुं शक्नोमि दर्पणे, किन्तु यः द्रष्टा वर्तते स नेत्रं नास्ति, द्रष्टा भिन्नः वर्तते। दर्शनक्रियायाः साधनं तस्य नेत्रं, दर्शनक्रियायाः साधनं नेत्रं, द्रष्टा वर्तते अपरः। दर्शनस्य विषयभूतनेत्रं भवितुं शक्नोति। नेत्रम् इत्युक्ते गोलकं वर्तते तत्। अस्तु, इदानीं ग्रहणं भवति न वा भवति? सर्वे भवति। अर्धसुप्ताः सन्ति। पंडितम् आत्मानं मन्यते। चैत्रः स्वात्मानमेव मन्यते, चैत्रः मन्यते। इत्युक्ते स्वकर्मकमनने अयं विद्यमानः वर्तते धातुः। स्वयमेव कर्म वर्तते यस्य मननस्य, मननक्रियायाः, तादृश्यां मननक्रियायां विद्यमानः यमन धातुः। तादृश्याः क्रियायाः बोधकः यमन धातुः। तस्मात् मन धातुः सुबन्ते उपपदे सति खश प्रत्ययः स्यात्। पंडितम् आत्मानं मन्यते, पंडितगङ्गस् मन धातुः खश प्रत्यये भवति। मन धातुः खश प्रत्यये सति खश प्रत्ययस्य अकारौ अवशिष्यते। अकारः अवशिष्यते। मन अ इति स्थितिः। खश प्रत्यय षित् वर्तते, सार्वधातुक संज्ञा भवति। सार्वधातुकत्वात् कर्तरि शप् इति भवेत्, किन्तु अयं धातुः दिवादिगणस्य, अतः दिवादिभ्यः शन् भवति। अत्र दिवादिभ्यः शन्। मन मन शन् खश प्रत्ययस्य अ। तदनन्तरं किं? मन प्रत्ययस्य यः विकरणं यद् विकरणं शन्, तस्य योजनायां सत्यां मन्य इति भवति। मन्य। अग्रे खश प्रत्ययस्य अकारेण सह अपि पररूपं भवति। तत्र अतो गुणे पररूपं, सूत्रेण पररूपतायां सत्यां मन्य। कृदन्तं किं? मन्य इति जातम् उत्तरपदं। तस्य पंडित इति उपपदेन सह समासे सति प्रातिपदिक संज्ञकस्य सुपः लुक् भवति। पंडित मन्य इति स्थिति। पंडित मन्य। मन्य इति खिदन्तम् उत्तरपदं। खिदन्तं, खिदन्तं किं वर्तते अत्र? मन्य इति खिदन्तं। खित् कः वर्तते? खश प्रत्यय खित् वर्तते। मन्य इति खिदन्तं वर्तते। खिदन्ते उत्तरपदे सति अजन्तस्य पूर्वपदस्य मुमागम विधानाय सूत्रं किम् अदृष्ट्वा वदतु कोऽपि? सागरः, त्वं वक्तुं शक्नोषि? मुमागम विधानाय सूत्रं किम्? भवान् वक्तुं शक्नोति? आरुर्द्विषदजन्तस्य मुम्, आरुषो द्विषतो अजन्तस्य मुमागमः स्यात् खिदन्ते उत्तरपदे नत्ववय अव्ययस्य इति सूत्रेण अत्र अजन्तस्य पूर्वपदस्य मुमागमे सति पंडितम् अग्रे मन्य वर्तते। पंडितं मन्य। मकारस्य मूढस्वारः भवति। पुनः वापदान्तस्य सूत्रेण वैकल्पिकपरस्य वर्णे सति मकारो एव जायते। मकारस्य स्थाने अनुस्वारः, अनुस्वारस्य स्थाने पुनः मकारः। पंडितं मन्य। अत्र सुप्रत्यये सति भवति पंडितं मन्यः। आत्मानं पंडितं मन्यते इति पंडितं मन्यः, गर्दभं मन्यः, विद्वद् मन्यः, मूर्खं मन्यः, नृपं मन्यः, यत् किमपि तत्र स्वात्मानं यद् मन्यते। पशुं मन्यः, ब्राह्मणं मन्यः, शूद्रं मन्यः, स्त्रीं मन्यः इति अपि भवति। नारीं मन्यः, यः स्वात्मानं किं मन्यते? नारी मन्यते, स भवति नारीं मन्यः इति। स्वकर्मकमनने एव भवति खश प्रत्ययः। किन्तु नीनि प्रत्ययस्तु स्वात्मानं मन्यते वात्मा अन्यं मन्यते। अन्यं पंडितं मन्यते वा स्वात्मानमेव पंडितं मन्यते, स भवति पंडितमानी।
अत्र तु अधस्तात् तत्शिलार्थस्य सम्बन्धो न वर्तते निनि प्रत्यय मननं, किन्तु निनि प्रत्यय तु अस्ति एव तत्र। तच्छेदार्थे अयमपि वस्तुतः शीले एव भवति, स्वात्मानं पण्डितं मन्यते इत्युक्ते किं वर्तते, पण्डितमन्नम् अस्य स्वभावः एव इति। यः यस्य स्वभावः हम्म। तस्य मननस्य का आवश्यकता? न तस्य कथनं क्रियते, अयं पुरुषः एतादृशः वर्तते इति। अपरः उष्णभोजी तस्य स्वभावः वर्तते, तर्हि कथनस्य आवश्यकता नास्ति वा? कस्मिंश्चित् स्थले कोऽपि गच्छति विशिष्टः पुरुषः, तदा तत्र सूचना दीयते, ओ इमे उष्णभोजिनः सन्ति वा अयम् उष्णभोजी वर्तते, अतः भोजनं पूर्वमेव निर्माय स्थापयन्तु, तदा न भवेत्, अयं भोजनं न करिष्यति। स्वभावस्य कथनं तु वयं कुर्मः एव, तदेव अत्र क्रियते। पण्डितं मन्यः, सः पुरुषः पण्डितं मन्यः वर्तते, नास्ति पण्डितः किन्तु स्वात्मानं पण्डितं मन्यते। तथा भगवान् अर्जुनं प्रति उक्तवान् न वा, अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे, गतासु न गतासूंश्च नानुशोचन्ति पंडिताः, त्वं स्वात्मानं पण्डितं मन्यसे किन्तु विचारधारा पण्डितस्य नास्ति त्वयि। कथं नास्ति, बहु पाण्डित्यं न वर्तते वा? भगवान् वदति नास्ति पाण्डित्यम्, अहं तु प्रथमे अध्याये तावत् पाण्डित्यं प्रदर्शितवान्, तत् पाण्डित्यं भिन्नं। पाण्डित्यम् इत्युक्ते भवति ये अशोच्याः तेषु ये शोकं न कुर्वन्ति, इत्युक्ते ये गतप्राणाः वा जीवितः तेषां विषये यः शोकं न करोति स भवति पण्डितः। त्वं तु शोकं करोषि, इदानीमेते सर्वे जीविताः, तान् सर्वान् इदानीमेव मृतान् मत्वा त्वं शोचसि, अतः त्वं पण्डितः नासि, त्वं पण्डितं स्वात्मानं मन्यसे, पण्डितं मन्यः असि इति। तत्र अस्ति अधिकारज्ञानेश्वर महाराजादीनां, ते तु वदति तत्र त्वं तु मूर्खः असि, स्वात्मानं पण्डितं मन्यसे। मित्रता तु तत्र आसीत् एव, भगवान् तु वक्तुं शक्नोति अर्जुनं प्रति मूर्खः असि इति, मित्रं प्रति मित्रं वक्तुं शक्नोति न वा? किमपि वक्तुं शक्नोति। पाण्डित्यं त्वं केवलं दर्शयसि किन्तु असि मूर्खः। तदेव बहवः जनाः पण्डितं मन्यः सन्ति किन्तु मूर्खाः, केचन पण्डिताः वर्तन्ते किन्तु मूर्खं मन्यः, तदेव प्रदर्शयन्ति। जडं मन्यः, स्वात्मानं जडं मन्यते, जडं तथैव प्रदर्शयति। अभवत् पण्डितं मन्यः, त्वं कः असि? पण्डितं मन्यः असि, मूर्खं मन्यः असि, पण्डितं मन्यः असि। एवं तर्हि पाण्डित्यं प्रदर्शनीयं, तथैव प्रश्ने कृते सति तस्य उत्तरं दातव्यं। तदा पण्डितं मन्यः। पण्डितमन्य शब्दस्य अर्थः मूर्खः अर्थे इत्यर्थः। तथैव नास्ति, कश्चन पण्डितः भवति, पण्डितं नास्ति किन्तु स्वयं मन्यते तथैव उभयत्र भवितुं शक्नोति न वा? सः पण्डितः वर्तते, मन्यते अपि। कश्चन पण्डितः नास्ति किन्तु मन्यते, भवितुं शक्नोति वा? यः ब्राह्मणः नास्ति किन्तु स्वात्मानं ब्राह्मणं मन्यते, यः ब्राह्मणः अस्ति स्वात्मानं ब्राह्मणं मन्यते, यः ब्राह्मणः अस्ति किन्तु स्वात्मानं ब्राह्मणं न मन्यते इति। तत्र प्रकारत्रयं भवितुं शक्नोति न वा? पण्डितमानी, तत्र पण्डितमानी अस्य अर्थः स्वात्मानं पण्डितं मन्यते वा अन्यं पण्डितं मन्यते। अहं स्वात्मानं पण्डितं मन्ये चेत् अहं पण्डितमानी, तथा च अहम् अपरं पण्डितं मन्ये चेदपि अहं पण्डितमानी। स्वात्मानं मन्यते अथवा अन्यं मन्यते। अस्माकं गुरवः बहु विद्वांसः, बहु पण्डिताः, तर्हि वयं पण्डितमानिनः, वयं कीदृशाः? पण्डितमानिनः। अस्माकं गुरवः पण्डिताः इति वयं मन्यामहे, अतः वयं पण्डितमानिनः। किन्तु तत्र पण्डितं मन्यः इति शब्दस्य प्रयोगः न भवति। खश प्रत्ययस्तु स्वात्मकर्मकमनने एव भवति। स्वात्मानम् एव यदा मन्यते तदा खच प्रत्ययः भवति, किन्तु स्वात्मानम् अथवा अन्यं यः कोऽपि मन्यते तस्मिन् स्थले मन धातु निनि प्रत्ययः भवति।
दर्शनीयमानी इति। सुन्दरीं मन्या आत्मानं सुन्दरी मन्यते सा सुन्दरीं मन्या स्वात्मानं सुन्दरीं मन्यते। यदा काचन स्वात्मानं सुन्दरीं मन्यते तदा किं भवति? सुन्दरी इति ङीष् प्रत्ययान्तं दीर्घान्तं वर्तते, तत्र ह्रस्वविधानाय सूत्रमग्रिमं प्रवर्तते। या स्वात्मानं कालीं मन्यते, या काचन नारी स्वात्मानं किं मन्यते? अहं काली अस्मि इति, काली माता काली मन्यते। कालीङ्गस् मन धातुः खश् प्रत्यय भवति। खश् प्रत्यये सति सार्वधातुकसंज्ञा, तत्र कर्तरि शपः अपवादभूतं दिवादिभ्यः शन् मन्य इति जातं। स्त्री वर्तते अतः अजाद्यतष्टा भवति मन्या। तस्य पूर्वेण पदेन सह उपपदेन सह समासः भवति काली ङस् मन्या। प्रातिपदिकस्य सुपः लुग् भवति काली मन्या, काली मन्या। अत्र मुमागमः भवत्येव केन सूत्रेण? आरुर्द्विषदजन्तस्य मुं सूत्रेण मुं भवति, किन्तु तस्मात् प्राक् अत्र ह्रस्वविधानाय सूत्रमग्रिमं प्रवर्तते। काली दीर्घान्तं वर्तते न वा? अत्र ह्रस्वविधानाय सूत्रमग्रिमं वर्तते खित्यनव्ययस्य खिति अनव्ययस्य। खिति सप्तमी विभक्तेः एकवचनम्, अनव्ययस्य षष्ठी विभक्तेः न अव्ययमिति अनव्ययं तस्य अनव्ययस्य। खिदन्ते परे पूर्वपदस्य ह्रस्वः, खिदन्ते उत्तरपदे परे सति पूर्वपदस्य ह्रस्वः स्यात्, किन्तु अव्ययस्य ह्रस्वः न भवति। यद् अव्ययं तत्र ह्रस्वः न भवति। प्रत्युदाहरणम् इदानीम् अहं दास्यामि। पूर्वम् उदाहरणं पश्यतु। खिदन्ते परे सति मन्या इति खिदन्तम् उत्तरपदं, कालीम् आत्मानं मन्यते, तत्र मन्या इति जातं न वा उत्तरपदं। मन धातोः खश् प्रत्यये कृते सति मन्या इति उत्तरपदं। तस्मिन् खिदन्ते उत्तरपदे परे सति काली इत्यत्र एतद्यत् पूर्वपदं काली इति पूर्वपदम् अस्य पदस्य ह्रस्वः सूत्रेण विधीयते। इदं पदं ह्रस्वं भवति, ह्रस्वे सति काली इति ह्रस्वान्तं जातं काली। तत्र पुनः अरुर्द्विषदजन्तस्य मुं सूत्रेण मुमागमे सति कालीं मन्या, कालीं मन्या। स्वात्मानं कालीं मन्यते सा कालीं मन्या इति। आत्मानं सुन्दरीं मन्यते सा सुन्दरीं मन्या, तत्रापि ह्रस्वः भवति सुन्दरीं मन्या। अहं बह्वी सुन्दरी अस्मि इति या काचन मन्यते सा सुन्दरीं मन्या। लौहपुत्तलिकावत् वर्तते शरीरं, लोह अयो वत् कृष्णवर्णीयं शरीरं, किन्तु ततोपि स्वात्मानं सुन्दरीं मन्यते। बहून् चूर्णानि योजयति, बहूनि चूर्णानि योजयित्वा स्वात्मानम् अहं सुन्दरी अस्मि इति मन्यते या काचन सा सुन्दरीं मन्या। सुन्दरीं मन्या जातं न वा? सुन्दरीं मन्या। सतीं मन्या आत्मानं या सती मन्यते, अहं पतिव्रता अस्मि इति या मन्यते सा भवति सतीं मन्या। सतीं मन्या या वस्तुतः नारी पतिव्रता वर्तते सापि स्वात्मानं सतीं मन्यते। या पतिव्रता नास्ति किन्तु ततोपि स्वात्मानं पतिव्रतां मन्यते इति भवति। कालीं मन्यते आत्मानं कालीं मन्यते। अव्ययस्य ह्रस्वः न भवति, अव्ययस्य ह्रस्वः यथा आत्मानं दिवा मन्यते, या रात्रिः आत्मानं किं मन्यते? दिवा मन्यते। शरत् पूर्णिमायाः या रात्रिः वर्तते रात्रिः सा स्वात्मानं किं मन्यते? दिवा मन्यते। एतावान् तत्र प्रकाशः भवति, यथा दिने प्रकाशः तथैव रात्रौ प्रकाशः। सा रात्रिः पौर्णमास्याः रात्रिः स्वात्मानं किं मन्यते? दिवा मन्यते। दिवा इति अव्ययपदं,
अस्मिन् उपपदे सति मन धातुः खश् प्रत्ययस्तु भवत्येव आत्माने खष्ट सूत्रेण। खश् प्रत्यय सति मन्या इति उत्तरपदं तु अस्ति एव अत्र। दिवा मन्यते, या रात्रिः स्वात्मानं किं मन्यते? अहं दिनम् अस्मि इति मन्यते। तत्र मन्या इति उत्तरपदं, पूर्वपदं वर्तते दिवा। अत्र खित्यनव्ययस्य इति सूत्रेण किं भवेत्? ह्रस्वः भवेत्। भवेत् वस्तुतः। यदि अनव्ययस्य पदं न स्यात् चेत् दिवा इति पदं किं वर्तते? अव्ययपदं। दिवा इति अव्ययपदम्। अव्ययस्य ह्रस्वः न स्यात् इति अत्र निषेधितम्। अतः ह्रस्वः न भवति। दिवा शब्दस्य ह्रस्वः अस्तु, किन्तु मुमागमः स्यात् न वा? न स्यात्। अरुषो द्विषतो जन्तस्य खिदन्ते उत्तरपदे सति मुमागमः स्यात् न तु अव्ययस्य। मुमागमोऽपि न भवति, ह्रस्वोऽपि न भवति। अतः दिवा मन्या इति रूपं। दिवा मन्या, दिवा मन्या रात्रिः इति प्रत्युदाहरणम्। एतत् सूत्रात् अनुवृत्तिः गच्छति तस्मिन् सूत्रे। अस्मात् सूत्रात् तस्मिन् सूत्रे अनुवृत्तिर्गच्छति। अनव्ययस्य इति पदं तत्र अनुवर्तते। कस्मिन् सूत्रे? अरुर्द्विषदजन्तस्य अस्मिन् सूत्रे। तस्मिन् सूत्रे अस्य पुटस्य अन्तिमं सूत्रं करणे यजः। करणे सप्तमी विभक्ते एकवचनं, यजः इति पंचमी विभक्तेः एकवचनं। करणे उपपदे सति यदि करणवाचकम् उपपदं वर्तते, करणवाचकम् इत्युक्ते किमपि साधनं, तस्य बोधके उपपदे सति भूतार्थे यज धातुः नीनि प्रत्ययः स्यात्। वर्तमानार्थे नास्ति इदानीं, भूतार्थे। इदानीं तु वयं वर्तमानार्थे प्रत्ययं कृतवन्तः, कर्तृर्थे च। स्वात्मानम् इदानीं मन्यते वा पूर्वं मन्यते स्म? पूर्वं मन्यते स्म, न इदानीं मन्यते। यदि च पूर्वं मन्यते इति प्रयोगं वयं कर्तुम् इच्छामः चेत् एतादृशः प्रयोगः भवेत्। अहं पूर्वं पण्डितं मन्यः आसम्। अहं पूर्वं पण्डितं मन्यः आसम्, किन्तु यदा अहं विदुषां सदसि गतवान् तदा अहं मूर्खं मन्यः इदानीं अस्मि। विदुषां यदा सामीप्ये वयं न गच्छामः तावत्पर्यन्तं वयं बहु विद्वांसः इति स्वात्मानं मन्यामहे। मण्डुक न्यायेन वयं स्वात्मानं बहु पण्डिताः इति मन्यामहे, किन्तु यदा विदुषां दर्शनं कुर्मः तदा अस्माकं सः गर्वः, अहङ्कारः समाप्तः भवति। भूतार्थे अयं प्रत्ययः कस्मिन् अर्थे विधीयते? इदानीं भूतार्थे विधीयते। इत्युक्ते भूतकालीनक्रियायाः वाचकः यज धातुः। तस्मात् यज धातुः णिनि प्रत्ययः कस्मिन् वाच्ये? कर्तृवाच्ये भवति। अयं प्रत्ययः कर्तरि प्रत्ययः भवति। सूत्रस्य अर्थं ज्ञातवन्तः भवन्तः। करणं यदि उपपदं वर्तते, करणकारकं यदि उपपदं वर्तते चेत् भूतकालीनक्रियायाः वाचकः यः यज धातुः। भूतकालीनक्रियायाः वाचकः यः यज धातुः। यज धातु क्रियावाचकः वर्तते। सा क्रिया वर्तमानकालीना क्रिया भवतु, भविष्यत्कालीना क्रिया भवतु, अतीतकालीना क्रिया भवतु, किन्तु सम्प्रति भूतकालीनक्रियायां विद्यमानः यः यज धातुः। तस्मात् यज धातुः कर्तृवाच्ये णिनि प्रत्ययः स्यात् इति सूत्रेण विधीयते। उदाहरणं पश्यन्तु। सोमेन इष्टवान्। सोमेन यः सोमयागं कृतवान् अस्ति, सोमनामकं यागं यः कृतवान् पुरुषः, स पुरुषः भवति सोमयाजी। सोमेन इष्टवान्। अत्र अलौकिकविग्रहवाक्यं कीदृशं भवेत्? सोमटा यज णिनि। सोमटा यज णिनि। यज धातो णिनि प्रत्यये कृते सति णिनि प्रत्ययस्य हि न अवशिष्यते। णिनि प्रत्यय णित् वर्तते, अतः अत उपधायाः सूत्रेण उपधायाः वृद्धिर्भवति। याज
याज् निनि प्रत्ययस्य इनि इति अवशिष्टे भागे योजिते सति याजिन् जिन् इति उत्तरपदम्। याजिन् इति कृदन्तम्। याजिन् इत्यनेन सह उपपदस्य सोम टा इत्यस्य समासे सति टा इति प्रातिपदिक संज्ञकस्य सुपः लुग् भवति। सोम याजिन् कः समासः भवति इदानीं? सोमयाजिन्। सोमयाजिन् इति शब्दस्य प्रथमायां किं रूपं? प्रथमाविभक्तेः एकवचने सोमयाजी। सोमयाजी इत्युक्ते सोमम् इष्टुं शीलम् अस्य इति अर्थः अत्र नास्ति, अपि तु सोमेन यः इष्टवान्, यः सोमयागं पूर्वं कृतवान् स भवति सोमयाजी। सोमेन कम् इष्टवान्? स्वर्गम् इष्टवान्। विष्णुम् इष्टवान्। इष्टवान् इत्युक्ते इच्छां कृतवान् इति न, इष्टवान् इत्युक्ते यज देवपूजा, विष्णुं पूजितवान्। सोमयागेन यः विष्णुं पूजितवान् सः भवति सोमयाजी। तथैव अग्निष्टोम याजी इत्यपि अग्निष्टोमेन यः यजनं कृतवान् सः अग्निष्टोमयाजी। यदि निनि प्रत्ययः स्यात् चेत् सोमयाजी शब्दस्य अर्थः सोमम् इष्टुं शीलं यस्य सः सोमयाजी इति भवेत्। सोम इति पदं जातिवाचकं न वर्तते। यदि चन्द्रवाचकं तर्हि जातिवाचकं भविष्यति, किन्तु यदि चन्द्रपरकः नास्ति इति इदं पदं, यदि यागविशेषपरकम् इदं पदं, तर्हि तत्पदं जातिवाचकं न स्यात् चेत् तच्छिलार्थे अपि णिनि प्रत्ययः भवितुं शक्नोति। स्वात्मानं सोमयाजी मन्यते, मन्यते न, सोमम् इष्टुं शीलम् अस्य सोमयागकरणं स्वभावः वर्तते, सः सोमयाजी। स्वभावः वर्तते, किन्तु इदानीं सः अर्थः नास्ति। अर्थः वर्तते यः सोमयागेन भगवन्तं पूजितवान् सः भवति सोमयाजी इति। केवलं यज धातुः कृतः यः लघुसिद्धान्तयाजी, लघुसिद्धान्तकौमुद्या यः आचार्यं पूजितवान् सः लघुसिद्धान्तयाजी इति। लघुसिद्धान्तकौमुद्या पूजनं स्वभावार्थे अपि भवितुं शक्नोति। सोमयाजी। सोम इति पदं तु चन्द्रपरकं नास्ति चेत् भवति जाति भिन्नवाचकं, णिनि प्रत्ययः भवितुं शक्नोति। पश्यन्तु, भवन्तौ उभौ अपि परस्परं न दृष्टवन्तौ पूर्वं। सोमयाजी इति अभवत्, अग्निष्टोमयाजी, सोमयाजी। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।